अथ गोसूक्तम् ॐ श्रीगुरुभ्यो नमः। हरिः ॐ आगावाग्मन्युतभद्रवक्त्रं सीदन्तु गोष्ठे रणयन्तस्मै प्रजापतेः पुरुरूपायश्चिरेन्द्राय पूर्वीरुषसो दुहाना इन्द्रो यज्वने प्रणते च शिक्षत्यपेद्ददाति नस्त्वं मुषायते भूयो भूयो रैमिदस्य वर्धयन्न भिन्नखिल्येति दधाति देवयुम् न तानशन्ति न दभाति तस्करो नासामामित्रोऽभ्यतिरादधर्षति देवांश्च याभिर्जयते ददाति च जोगित्ताभिस्तचते गोपतिः सह न ता अर्वारेणुककाटो अश्नुते न संस्कतत्रमुपयन्ति ता अभि उरुगायमभयन्तस्य ता अनुगावो मर्त्यस्य विचरन्ति यज्वरः गावो भगो गाव इन्द्रो मे अच्छान् गावः सोमस्य प्रथमस्य भक्षः इमाया गावस्य जनास इन्द्र इच्छामीध्यता मनसा चिदिन्द्रम् यूयं गावो मेद यथा कृशञ्चिदश्रीरञ्चित् कृणथा सुप्रतीकम् भद्रं ग्रहं कृणुथ भद्रवाचो बृहद्गो वय उच्यते सभासु प्रजापते सूयवसं वृषन्ति शुद्धा अपस्सु प्रपाणे पिबन्ति मावस्तेन ईशतमाकशं सः परिवोहेति रुद्रस्य भृज्या उपेदमुपपर्चनमासु गोषुपभृज्यताम् उपर्षभस्य रेतस्युपेन्द्रतव वीर्ये ऋचो अक्षरे परमेभ्यो मन्यस्मिन् देवा अधिविश्वे निषेदुः यस्तन्न वेद किमृचा करिष्यति येत्तद्विदुस्त इमे समासते। हरिः ॐ।